శ్రీమన్నారాయణీయము అష్టమస్కంద పరిచ్ఛేదము 26వ దశకము గజేంద్రమోక్షం. ఇంద్రద్యుమ్నః పాండ్యఖండాధిరాజః త్వద్భక్తాత్మా చంద్రనాద్రౌ కదాచిత్ త్వత్సేవాయాం మగ్నధీరాలు లోకే నైవాగస్త్యం ప్రాప్తమాతిథ్యకామం. कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्. दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपोखीयं वशाभिः सर्वाञ्जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः. स्वेनास्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्पृणुन्नोभिरेमे. हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम्. त्वत्सेवाया वैभवाद्धुर्निरोधं युध्यन्तन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्धै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम्. आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठन् स्तोत्रश्रेष्ठं सोऽन्वगादीत्परात्मन्. श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात्. हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म. एतद्वृत्तं त्वाञ्च माञ्च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्तैनं तेन सार्थं गतस्त्वं विष्ण्यं विष्णो पाहि वातालयेश. గజేంద్రమోక్షము అను 26వ దశకం సమాప్తము. హరే శ్రీనివాస.